Sriman Venkatanatharya Kavitarkika Kesari Vedantacharya Varyo Me Sannidhattam Sadahrudi Manatita Pratita Vibhava Mangalam Mangalana Vakshapitim Madhuvijayino Bhushayantim Swakantya Pratyakshanushravika Mahima Prathininam Prajana Shreyo Murtim Shriyama Sharanastvam Sharanyam Prapadye Avirbhavat Kalashajaladhavatvareva Piyasyaha Sthalam Yasya Sarasijavanam Vishnu Vakshasthalam Bhuma Yasya Bhuvanam Akhilam Devi Divyam Padamva Stoka Pragnyairanavadhi Gunastu Yase Sakatham Tvam Stotavyatvam Dishati Bhavati Dehi Bhistoyamana Tamevatvamani Dargati Stotumasham Samanaha Siddharambhas Sakala Bhuvanashlaghaniyo Bhaveyam Sevapeksha Tava Charanayo Shreyase Kasya Nasyat Yat Sankalpa Bhavati Kamale Yatra Dehinyamisha Janmasthema Pralaya Rachana Jangama Jangamana Tatkalyanam Kimapi Yaminame Kalakshyam Samadham Purnam Tejas Purati Bhavati Padalaksharasantham Nishpratyuha Pranaya Ghatitam Devi Nityanapayam Vishnustvam Chetyanavadhi Gunadvandvamanyonyalakshyam Sheshaschittam Vimalamanasamaulayascha Shrutinam Sampadyante Viharana Vidhau Yasya Shaya Visheshah Muddeshyatvam Janani Bhajato Rujjito Padhigandham Pratyagrupe Havishiyuvayo Rekasheshitva Yogat Padme Patyus Tavachanigamair Nityaman Vishyamano Navachedam Bhajati Mahimanatayan Manasamdaha Pashyanti Shushruti Shuparitas Suri Vrindena Sardham Madhye Kritya Triguna Phalakam Nirmita Sthana Bhedam Vishwadhisha Pranayini Sada Vibhramadyuta Vrittam Brahmeshadya Dadhati Yuvayo Rakshasara Pracharam Asyeshana Tvamasi Jagatas Samshrayanti Mukundam Lakshmi Padma Jaladhitanaya Vishnu Patnindireti Yannamani Shruti Paripananyeva Mavartayanto Navartante Durita Pavana Prerite
जन्मचक्रे त्वामेवाहु कतिचिदपरे त्वत्प्रियं लोकनाथम् किं तैरन्तःकलहमलिनैकिञ्चिदुत्तीर्यमग्रैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनाम् भावारूढौ भगवति युवां दम्पते दैवतं नः आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः आचख्युस्त्वां प्रियसहचरीमैकमत्योपपन्ना प्रादुर्भावैरपि समतनु प्राध्वमन्वीयसे त्वम् दूरोत्क्षिप्तैरिव मधुरता दुद्धराशेस्तरङ्गैः धत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वे तुङ्गस्तनभरणता तप्तजाम्बूनदाभा यस्यां गच्छन्त्युदय विलयैर्नित्यमानन्दसिन्धा इच्छा वेगोल्लसितलहरी विभ्रमव्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुष किं करो मे रुधन्वा यस्यां नित्यं नयनशतकैर्येकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीः अग्रे भक्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वाम् पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भा कनककलशैरभ्यषिञ्चन् गजेन्द्राः आलोक्य त्वामृतसहजे विष्णुवक्षस्थलस्था शापाक्रान्ता शरणमगमन् सावरोधा सुरेन्द्रः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति आर्तत्राणं रतिभिरमृता सारनीलाम्बुवाहैः अम्भोजानामुषसिमिषतामन्तरङ्गैरपाङ्गैः यस्यां यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यां तस्यामहमहमिकां तन्वते सम्पदोघाः योगारम्भद्वरितमनसो युष्मदैकान्त्ययुक्तम् धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनाय तेषां भूमे धरपति गृहादम्बरादम्बुधेर्वा धारा निर्यान्त्यधिकमधिकं वाञ्छितानां वसूना
श्रेयस्कामा कमलनिलये चित्रमाम्नाय वाचाम् चूडापीडं तव पदयुगं चेतसाधारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिता श्रग्विणः सञ्चरन्ति ऊरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजनन ग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयन्ते जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुम् सेवे देवि त्रिदश महिला मौलिमालार्चितं ते सिद्धिक्षेत्रं शमित विपदां सम्पदां पादपद्मम् यस्मिन्नीशन्नमित शिरसो यापयित्वा शरीरम् वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितदयै सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मे तापत्रय विरचिते गाढतप्तं क्षणं मा आकिञ्चन्यग्लपितमनघैरार्द्रयेथ कटाक्षैः सम्पद्यन्ते भवभयतमीभानवस्त्वत्प्रसादात् भावा सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वामहमिह यत शीतलोदारशीलान् भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वम् किं ते भूय प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानाम विकलनिधि कापि कारुण्यसीमा नित्यामोदा निगमवचसा मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवन प्रार्थना कामधेनुः
ಉಪಚಿತ ಗುರು ಭಕ್ತೇರುತ್ಥಿತಂ ವೆಂಕಟೇಶಾತ್ ಕಲಿ ಕಲುಷ ನಿವೃತ್ತಿ ಕಲ್ಪಮಾನಂ ಪ್ರಜಾನಂ ಸರಸಿಜ ನಿಲಯಾಯ ಸ್ತೋತ್ರ ಮೇ ತತ್ ಪಠಂತಃ ಸಕಲ ಕುಶಲ ಸೀಮಾ ಸಾರ್ವಭೌಮಾ ಭವಂತಿ ಕವಿತಾರ್ಕಿಕ ಸಿಂಹಾಯ ಕಲ್ಯಾಣ ಗುಣಶಾಲಿನೇ ಶ್ರೀಮತೇ ವೆಂಕಟೇಶಾಯ ವೇದಾಂತ ಗುರವೇ ನಮಃ.